हरि ओम गणनाथ सरस्वते रविशोक्र बृहस्पते पंचेतानि संस्मरे नित्यां वेदवाणी प्रवर्तयेत श्रीवेदपुरुषाय नमः श्रीगणेशाय नमः श्री सरस्वती देव्यै नमः हरि ओम गणानान्त्वा गणपतिग्गो हवामहे प्रियानन्दवा प्रियपतिग्गो हवामहे निधीनान्त्वा निधिपतिग्गो हवामहे वश मम आहमजानि गर्भधमा त्वमजासि गर्भधमायाम्बे अम्बिके अम्बालिके नमानयति कश्चनः ससत्यस्वकः सुभद्रिका पंपे लब्बासनिम्मा स्वस्ति न इन्द्रो बृहस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति न बृहस्पतिर्दधातु बृहत्स्वा मरुतः कृष्णमातरः शुभञ्जाबनो विदथे कुजमयः अग्निजिह्वा मनवः सौरचक्षसो विश्वेनो देवा अवशागमान्यः भद्रां कर्णेभिः शृणुयाम देवा भद्रां पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गस्तुष्टवागोषस्तनो भृडसेमहि देवहितं यदायुः शतमिन्न शरदो अन्त्यदेवाद्रानचक्राजरसन्दनो नम पुत्रासो यत्र पितरो भवन्ति मानो मध्यारेरिखतायुर्गन्तोः अदितिर्जोरदितिरन्तरिक्षमदितिर्माता सपिता सपुत्रः विश्वे देवा अदितिः पञ्चजनादितिर्जातमदितिर्जनित्वं माद्योः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्मशान्तिः सर्वगो शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधिः जतो यतः समीहसे ततो न अभयं कुरु षण्णः कुरु प्रजाभ्यो भयन्नः पशुभ्यः हरिः ओम शान्तिः शान्तिः शान्तिः। श्रीमन्महागणाधिपतये नमः श्रीलक्ष्मीनारायणाभ्यां नमः वाणीहिरण्यगर्भाभ्यां नमः सचीपुरन्दराभ्यां नमः धर्माय नमः वासुदेवाय नमः मातृपितृचरणकमलेभ्यो नमः कुलदेवताभ्यो नमः ग्रामदेवताभ्यो नमः स्थानदेवताभ्यो नमः एतत् कर्म प्रधान लक्ष्म्यै नमः गणेशाम्बिकाभ्यां नमः गणेशाम्बिकाभ्यां नमः आवाहित अनावाहित सर्वेभ्यो देवी देवताभ्यो नमः सिद्धि सहिताय श्रीमन्महागणाधिपतये नमः। ओम सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो विनायकः धम्रकेतुरगणारध्यक्षो भालचन्द्रो गजाननो द्वादशैतानि नामानि यः पठेत् शृणुयाद्यपि विद्यारम्भे विवाहे च प्रवेशे पूजने तथा संग्रामे सङ्कटे चैव विघ्नस्तस्य न जायते शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत सर्वविघ्नोपशान्ते अवीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमस्तुते। मङ्गलम्।